पृथिवी यतो यतो द्या वा पृथिवीनिष्टदक्षुः द्या वा पृथिवीनिष्टदक्षुर्निष्टदक्षुर्द्या वा पृथिवी द्या वा पृथिवीनिष्टदक्षुः द्या वा पृथिवी द्या वा पृथिवी निस्तदक्षुरिति निः तदक्षुः मनीषिणो मनसा मनसा मनीषिणो मनीषिणो मनसा पृच्छत पृच्छत मनसा मनीषिणो मनीषिणो मनसा पृच्छत मनसा पृच्छत पृच्छत मनसा मनसा पृच्छतेदित् पृच्छत मनसा मनसा पृच्छतेत् पृच्छतेदित् पृच्छत पृच्छतेदुदत्तद्वित् पृच्छत पृच्छतेदुदत् इदुदत्तद्विदिदुदद्यद्यत्तद्विदिदुदद्यत्